वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वला। विचर्षणिः नः पोदासपुनादुमा पुनन्दुमादेव जनाः पुनन्दुमनोधिया पुनन्दु विश्व आयवः जातवेदः पवित्रमत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतुगुम्रणो यत्ते पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मतेन पुनेमहे उभाभ्याम् देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे वैश्वदेवी पुनते देव्यागात् यस्यै भक्वेस्तनो वेदपृष्ठाः तया मदन्तः स्वधमाद्येषु वयज्ञस्यामपतयोरयेणाम् वैश्वानरो अश्मेधर्मा पुनातो वातः प्राणेने शिरोमयो भोः यावा पृथिवी पयसा पयोभिः रतावरे यज्ञये मा पुनीताम् बृहद्भिः समेतस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमाम् येन देवा अपुनता तेनापो दिव्याङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरभ्येते ऋषिभिः सम्भृतगं रसम् सर्वगं सपोतमश्नाते स्वरितं मातरिश्वना पावमानेर्यो अभ्येते ऋषिभिः सम्भृतगं रसम्
तस्मै सरस्वते दुहे क्षीरम् सर्पैर्मधोदकम् पावमाने स्वस्तयनेः उदगाहि पयस्वतेः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकम् हितम् पावमानेर्दिशन्तु नः इमल्लोकमथो अमम् कामान् समर्थयन्तु नः देवीर्देवैः समावृताः पावमाने स्वस्तयनेः सुदुःखितस्तुतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकम् हितम् येन देवा पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु प्राजापत्यम् पवित्रम् शतोद्यामगम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुणेमहे इन्द्रसुनीति बहवा पुनातु सोमस्वस्यावरुणः समीच्या यमो राजा प्रवृणाभिः पुनातवेदामोर्जयन्त्या पुनादौ भूर्भुवः सुवः तच्छयोरावृणीमहे गातम् यज्ञाय गातम् यज्ञपतये दैवे स्वस्तिरस्वः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजम् षण्णो अस्तुद्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः स्वाहाग्नेत्रेभ्यो देवेभ्यः पुरसद्भ्यः स्वाहा यमनेत्रेभ्यो देवेभ्यो दक्षिणसद्भ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यः पश्चात्सद्भ्यः स्वाहा मित्रावरोणनेत्रेभ्यो वा मरुन्नेत्रेभ्यो वा देवेभ्यः उत्तरसद्भ्यः स्वाहा सोमनेत्रेभ्यो देवेभ्यः उपरिसद्भ्यो दुवस्मद्भ्यः स्वाहा ये देवा अग्निनेत्राः पुरसदस्तेभ्यः स्वाहा ये देवा यमनेत्रा दक्षिणसदस्तेभ्यः स्वाहा ये देवा विश्वदेवनेत्राः पश्चात्सदस्तेभ्यः स्वाहा ये देवा मित्रावरुणनेत्रा वा वरुणनेत्रा वोत्तरसदस्तेभ्यः स्वाहा ये देवा सोमनेत्रा उपरिसदोदुवस्वन्दस्तेभ्यः स्वाहा अग्ने सहस्वप्रताना अभिमादेरपास्य दुष्टरस्तरन्नरादेर्वर्चोदा यज्ञवाहसे देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् ओष्णाहस्ताभ्याम् उपाग्नेशोर्वीर्येण जुहोमि ततज्ञरक्षस्वाहा रक्षासां त्वावधाय वधिष्म रक्षामुष्यत्वावधाय ममावधिष्मा युषाणाद्वाद्यस्य वेतु स्वाहा अपो देवा मधो मतेरगृभ्रन्नोर्जस्वते राजस्वश्चितानाः राधर्मित्रावरुणा अभ्यषिञ्चन्याभिरिन्द्रमनाय अत्यरातेः विष्णु ऊर्मिराशिराष्ट्रदाराष्ट्रं मे देहि स्वाहा विष्णु ऊर्मिराशिराष्ट्रदाराष्ट्रममुष्मे देहि वृषसेनाशिराष्ट्रदाराष्ट्रं मे देहि स्वाहा वृषसेनाशिराष्ट्रदाराष्ट्रममुष्मे देहि
अर्थतस्थराष्ट्रदाराष्ट्रं मे दत्त स्वाहार्थतस्थराष्ट्रदाराष्ट्रममुष्मे दत्त ओजस्वते स्थराकृदाराष्ट्रं मे दत्त स्वाहोजस्वते स्थराकृदाराष्ट्रममुष्मे दत्त आपपरिभागने स्थराकृदाराष्ट्रं मे दत्त स्वाहापरिभागने स्थराकृदाराष्ट्रममुष्मे दत्त अपाम्बतेरसिराकृदाराष्ट्रं मे देहि स्वाहापाम्बतेरसिराकृदाराष्ट्रममुष्मे देहि अपाङ्गर्भोऽसिराकृदाराष्ट्रं मे देहि स्वाहापाङ्गर्भोऽसिराकृदाराष्ट्रममुष्मे देहि सूर्यावर्चसस्थराकृदाराष्ट्रं मे दत्त स्वाहा सूर्यावर्चसस्थराकृदाराष्ट्रममुष्मे दत्त सूर्यत्वचस्थराकृदाराष्ट्रं मे दत्त स्वाहा सूर्यत्वचस्थराकृदाराष्ट्रममुष्मे दत्त व्रजक्षतस्थराकृदाराष्ट्रं मे दत्त स्वाहा व्रजक्षतस्थराकृदाराष्ट्रममुष्मे दत्त वाशास्थराकृदाराष्ट्रं मे दत्त स्वाहा वाशास्थराकृदाराष्ट्रममुष्मे दत्त मान्दास्थराकृदाराष्ट्रं मे दत्त स्वाहा मान्दास्थराकृदाराष्ट्रममुष्मे दत्त चत्वारे स्थराकृदाराष्ट्रं मे दत्त स्वाहा चत्वारे स्थराकृदाराष्ट्रममुष्मे दत्त जानभृतस्थराकृदाराष्ट्रं मे दत्त स्वाहा जानभृतस्थराकृदाराष्ट्रममुष्मे दत्त विश्वभृतस्थराकृदाराष्ट्रं मे दत्त स्वाहा विश्वभृतस्थराकृदाराष्ट्रममुष्मे दत्त श्रेष्ठास्थराकृदाराष्ट्रं मे दत्त स्वाहा श्रेष्ठास्थराकृदाराष्ट्रममुष्मे दत्त आपस्वाराज्ञस्थराकृदाराष्ट्रममुष्मे दत्त सम्मधोमतेर्मधोमते विपृच्छन्तां महे क्षत्रियाय वन्दानाः अनाधृष्टा सेदतसहौजसा महे क्षत्रियाय दधते सविता त्वा प्रसवानाज्ञसुमतामग्निर्गृहपातेनाज्ञ सोमो वनस्पतेनां बृहस्पतिर्वाच इन्द्रो ज्येष्ठ्याय रुद्रः पाशूनां मित्रः सत्याय वरुणो धर्मापतेनाम् इमं देवा असपत्नज्ञासो बद्धं महते क्षत्राय महते ज्येष्ठ्याय ये माममुष्या पुत्रममुष्या पुत्रमस्ये विषे एष वः कुरवो राजेश वः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाज्ञराजा सोमस्य त्विषेरस्य अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा ओष्णे स्वाहा बृहस्पतये स्वाहा इन्द्राय स्वाहा गणेशाय स्वाहा श्लोकाय स्वाहा घोषाय स्वाहा
भगाय स्वाहा आर्यम्ने स्वाहा सवितुर्वः प्रसव उत्पन्नां यच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः अने भ्रष्टमसि वाचो बन्धुस्तपोजा सोमस्य धात्रमसि स्वाहा राजस्वाहा सधमादोद्युम्नेरायता अनाधृष्टा अपस्योऽवसानाः पत्स्यासु चक्रे वरुणः सधस्थामपाग् शिशुर्मातृतामास्वन्तः क्षत्रस्योल्बमसि क्षत्रस्य जरायवसि क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि इन्द्रस्य वार्त्राघ्नमसि त्वयायं वृत्रं वद्यान्मित्रस्यासि वरुणस्यासि रुजासि ध्रुवासि क्षुपासि पातेनं प्राञ्चं पातेनं प्रत्यञ्चं पातेनं तिर्यञ्चं दिग्भ्यः पाद आविर्मार्या आवित्त अग्निर्गृहपातिरावित्त इन्द्रो वृद्धश्रावा आवित्तः पूषा विश्ववेदा आवित्तो मित्रावरुणो धृतव्रतौ आवित्तेद्या वा पृथिवे विश्वशम्भो आवित्तादितिरुरुषर्मा अवेष्टादन्तशोका प्राचेमारोह गायत्रे त्वावतो कथं तरज्ञसामत्रिवस्तोमो वसन्तर्तो ब्रह्मद्रवेणम् दक्षिणामारोहतृष्टत्वावतो बृहत्सामा पञ्चदशस्तोमोऽग्रेष्मरतो क्षत्रं द्रवेणम् प्रतेजे मारोह जगते त्वावतो वैरोपज्ञसामा सप्तदशस्तोमो वर्षाऋतुर्विद्रवेणम् उदेः जयमारोहानुष्टुप्त्वावतो वैराजज्ञसामेः कविज्ञसस्तोमः शरदृत फलं द्रवेणम् ऊर्ध्वमारोह पङ्क्तिस्त्वावतो शाक्वरैवते सामाने तृणवत्रयस्त्रिज्ञसौ स्तोमो हेमन्तशिशिराऋतो वर्चो द्रवेणम् प्रत्यस्तन्नमो च शिरः सोमस्य त्विषेरसि तवेव मे त्विषर्भूयात् मृत्योः पाह्योजोऽसि सहो अस्य मृतमसे हिरण्यरोप उषसो विरोभ उभा इन्द्र उदेतः सूर्यश्च आरोहतं वरुणमित्रगर्तं ततश्चक्षाधामदेदिन्दुदिञ्च मित्रासि वरुणोऽसि सोमस्य त्वाद्युम्नेनाभिषिञ्चाम्यग्निर्व्राजसा सूर्यस्य वर्चसा इन्द्रस्येन्द्रियेण मरुतामोजसा क्षत्राणां क्षत्रपतिर्ध्यते दिद्योन्पाहे इमं देवा असपत्नग्सो बद्धं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्याय इममामो ममोष्य पुत्रममोष्याः पुत्रमस्य विषे एष वः कुरवो राजेश वः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाग्नराजा प्रपर्वातस्य वृषभस्य पृष्ठान्नावश्चरन्ते स्वस्य च ययानाः ता आववृत्रान्नधरा गुदत्ता अहिं बोध्न्यमनुरेयमाणाः
विष्णोर्विक्रमा नमसि विष्णोर्विक्रान्तमसि विष्णोक्रान्तमसि प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तव यज्ञस्याम पतयोरयेण रुद्रायत्ते क्रविपरन्नाम तस्मै हुतमस्य मेष्टमसि स्वाहा इन्द्रस्य वज्रोऽसि मित्रावरुणयोस्त्वा प्रशास्त्वा प्रशिषायुनज्मे अव्याधाये त्वा स्वधाये त्वारिष्टफल्गुणः मरुताम्रसवेन जयापाममनसा समिन्द्रियेण माता इन्द्रते वयन्दोराषालयुक्तासो अब्रह्मता विदसामा तिष्ठारथमधियद्वज्रहस्तारश्मिन् वयुवसेष्वश्वान् अग्नये गृहपातये स्वाहा सोमाय वनस्पतय स्वाहा इन्द्रस्येन्द्रियाय स्वाहा मरुतामोजसे स्वाहा पृथिवीमाधर्मामाहिज्ञशर्मा अहं त्वाम् अग्नशश्वजषद्वसोरं दर्क्षसद्धोता वेदिषदते धर्तरो न सत् वृषद्वारसदृतसद्यो ओपसदब्जा गोजारतजा अग्रजारतं बृहत् यदस्यायोरस्यायोर्मे देहि युङ्गासि वर्चोऽसि वर्चोः मे देहि ओ यस्योर्जम्मये देहेन्द्रस्य वां बाहो वीर्यकृता उपावाहरामे स्योनासे सुषदासे क्षत्रस्य योनेरसे स्योनामासे सुषदामासे क्षत्रस्य योनिमासे निशासादधृतौ रातो वरुणस्वा साम्राज्याय सुक्रतोः अभिभोरस्य नामेतास्ते पञ्चदिश कल्पन्ताम् ब्रह्मज्ञस्त्वं ब्रह्मासे सवितासे सत्यप्रासवो वरुणासि सत्यौजाः इन्द्रोऽसि विशौजा रुद्रोऽसि शुशेवः प्रियङ्करश्रेयस्करभूयस्करः इन्द्रस्य वज्रोऽसि तेन मेरध्या अग्नः पृथुर्धर्मानस्पतिर्युषाणो अग्नः पृथुर्धर्मानस्पतेः आद्यस्य हविषो वेदु स्वाहा स्वाहा कृता सूर्यस्य रश्मिभरयतध्वग् सजातानां मध्यमेष्ठ्याया सवित्रा प्रासवित्रा सरस्वत्या वाचा त्वष्ट्रारूपे पूष्णा पशुभिरिन्द्रेणास्मै बृहस्पतिना ब्रह्मणा वरुणेनौजसाग्निना तेजसा सोमेन राज्ञा विष्णुना देवतायादशम्यमै यज्ञं विष्णुमाप्नवाणे अश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्वेन्द्राय सूत्राम्ने पच्चस्व वायोः पोतः पवित्रेण प्रत्यं सोमो अतिश्रुतः इन्द्रस्य युज्यः सखाः
कुपिदङ्गयवामन्तो यवञ्चिद्यथादान्त्यानुपूर्वं वियोया इहे हेषां कृणुहि भोजनानि ये बर्हिष नम उक्तिर्न जग्मुः उपयामगृहेतोऽस्यश्वेभ्यां वैषते योनिर्माध्येभ्यां यामगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्ये त्वेन्द्राय त्वा सुत्राम्ने युवज्ञासुरामामश्विना नमो च आसुरे स च विपिपानासो भस्पते इन्द्रं कर्म स्वावतम् पुत्रमेव पितरा अश्विनो भेन्द्रावधक्काव्यैर्दग्धसनाभिः यत्स्वरामं व्यपेवश्च चेभिः सरस्वते त्वामघवन्नभिष्णक् वै एषः शिशीर्षति यः सङ्ग्राममिति संग्रामं जिगीषति अग्निः खलु वै देवानां वाजसृदिति वाजासृत् अग्निम् एव वाजसृतमिति वाजासृतं स्वेन भागधेयेनेति भागधेयेन उपेति धावति धावति वाजं हन्ति वृत्रं जयति तं सङ्ग्राममिति संग्रामम् अथो इति अग्निः इव न प्रतिधृष इति प्रतिधृषे भवति अग्नये अग्निवत इत्यग्निवत पुरोडाशम् अष्टाकपालमित्यष्टाकपालं दृति वपेत् यस्य अग्नौ अग्निम् अभ्युद्धरेयुरित्यभि उद्धरेयुः निर्दिष्टभाग इति निर्दिष्टभागः वै एतयोः अन्यः अनिर्दिष्टभाग इत्यनिर्दिष्टभागः अन्यः तौ सम्भवन्तविति सम्भवन्तौ यजमानम् अभीसमिति भवतः सः ईश्वरः आर्तिम् आर्तोरित्या अर्थोः यत् अग्नये अग्निवत इत्यग्निवत निर्वपतीति निवपति भागधेयेनेति भागधेयेन एव एनौ शमयति न आर्तिम् एति ऋच्छति यजमानः अग्नये ज्योतिष्मते पुरोडाशम् अष्टाकपालमित्यष्टाकपालं निरिति वपेत् यस्य अग्निः उद्धृत इत्युत हृतः अहुते अग्निहोत्र इत्यग्निहोत्रे उद्वायेदित्युत वायेत् अपरः आदीप्येत्य आदीप्य अनुद्धृत्य इत्यनु उद्धृत्यः इति आहुः तत् तथा न कार्यं यत् भागधेयमिति भागधेयम् अभीति पूर्वः उद्ध्रियत इत्युत ह्रियते किम् अपरः अभि उदिति ह्रियेत इति तानि एव अवक्षानानीत्यवक्षानानि सन्निधायेति सन्निधाय मन्थेत् इतः प्रथमं यज्ञे अग्निः स्वात् योनेः अधीति जातवेदा इति जातवेदाः सह गायत्र्या त्रिष्टुभा जगत्या देवेभ्यः हव्यं वहतु प्रजानन्निति प्राजानन् इति छन्दोभिरिति छन्दःभिः एव एनं स्वात् योनेः प्रेति जनयति एषः वासः अग्निः इति आहुः ज्योतिः तु वै अस्य परापतितमिति परापतितम् इति यत् अग्नये ज्योतिष्मते निर्वपतीति निवपति यत् एव अस्य ज्योतिः परापतितमिति परापतितं तत् एव अवेति रुन्धे वैश्वानरं द्वादशकपालमिति द्वादशकपालं तरिति वपेत् वारुणं चरुम् दधिक्रावण्य इति दधिक्रावण्ये चरुम् अभिशस्यमान इत्यभिशस्यमानः यत् वैश्वानरः द्वादशकपाल इति द्वादशकपालः भवति संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरेणेति संवत्सरेण एव एनं स्वदयति
अपेति पापं वर्णं हते वारुणेन एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावण्येति दधिक्रावण्णा पुनाति हिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाति एव एनम् आद्यम् अस्य अन्नं भवति एता एव निरति पपेत् प्रजाकाम इति प्रजाकामः संवत्सर इति संवत्सरः वै एतस्य अशान्तः योनिं प्रजाया इति प्रजायै पशूनां निरति दहति यः अलम् प्रजाया इति प्राजायै सन् प्रजामिति प्राजां न विन्दते यत् वैश्वानरः द्वादश कपाल इति द्वादश कपालः भवति संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव भागधेयेनेति भागधेयेन शमयति सः अस्मै शान्तः स्वात् योनेः प्रजामिति प्राजा प्रेति जनयति वारुणेन एव एनं वरुणपाशादिति वरुणपाशात् मुञ्चति दधिक्रावण्येति दधिक्रावण्णा पुनाति हिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाति एव एनं विन्दते प्रजामिति प्राजा वैश्वानरम् द्वादश कपालमिति द्वादश कपालं निरति वपेत् पुत्रे जाते यत् अष्टाकपाल इत्यष्टाकपालः भवति गायत्र्या एव एनं ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन पुनाति यत् नवकपाल इति नवकपालः त्रिवृतेति त्रिवृता एव अस्मिन् तेजः दधाति यत् दशकपाल इति दशकपालः विराजेति विराजा एव अस्मिन् अन्नाद्यमित्यन्न अद्यं दधाति यत् एकादशकपाल इत्येकादशकपालः त्रिष्टुभा एव अस्मिन् इन्द्रियं दधाति यत् द्वादशकपाल इति द्वादशकपालः जगत्या एव अस्मिन् पशून् दधाति यस्मिन् जाते एताम् इष्टिं निर्पपतीति निःपपति पूतः एव तेजस्वी अन्नाद इत्यन्न अधः इन्द्रियावी पशुमानिति पशुमान् भवति अवेति वै एषः सुवर्गादिति सुवहागात् लोकात् छिद्यते यः दर्शपूर्णमास याजीति दर्शपूर्णमास याजी सन् अमावास्यामित्यमावास्यां वा पौर्णमासीमिति पौर्णमासीं वा अतिपादयतीत्यतिपादयति स्वर्गायेति सुवहागाय हि लोकाय दर्शपूर्णमासाविति दर्शपूर्णमासौ इज्येते इति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरति वपेत् अमावास्यामित्यमावास्यां वा पौर्णमासीमिति पौर्णमासीं वा अतिपाद्येत्यतिपाद्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव प्रीणाति अथो इति संवत्सरमिति संवत्सरम् एव अस्मै उपेति दधाति सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्य इति समष्ट्यै अथो इति देवता आह एव अन्वारभ्येत्यनु आरभ्य सुवर्गमिति सुवहागं लोकम् एति वीरहेति वीरः वै एषः देवानां यः अग्निम् उद्वासयत इत्युत वासयते न वै एतस्य ब्राह्मणाः ऋतायव इत्यर्थायवः पुरा अन्नम् अक्षन् आग्नेयम् अष्टाकपालमित्यष्टाकपालं निरति वपेत् वैश्वानरम् द्वादशकपालमिति द्वादशकपालम् अग्निम् उद्वासयिष्यन्नित्युत वासयिष्यन् यत् अष्टाकपाल इत्यष्टाकपालः भवति अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रः अग्निः यावान् एव अग्निः तस्मै आतिथ्यं करोति
अथो इति यथा आजनं यते अवसं करोति तादृक् एव तत् द्वादशकपाल इति द्वादश कपालः वैश्वानरः भवति द्वादश मासाः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः खलु वै अग्नेः योनिः स्वाम् एव एनं योनिं गमयति आद्यम् अस्य अन्नं भवति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् मारुतं सप्तकपालमिति सप्तकपालं ग्रामकाम इति ग्रामकामः आहवनीय इत्याहवनीये वैश्वानरम् अधीति श्रयति गार्हपत्य इति गार्हपत्ये मारुतं पापवस्य सस्येति पापवस्य सस्या विधृत्या इति विधृत्यै द्वादशकपाल इति द्वादशकपालः वैश्वानरः भवति द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै सजातानिति सा जातान् च्यावयति मारुतः भवति मरुतः वै देवानां विषः देवविषेणेति देवविषेण एव अस्मै मनुष्यविषमिति मनुष्यविषम् अवेति रुन्धे सप्तकपाल इति सप्तकपालः भवति सप्तगणा इति सप्तगणाः वै मरुतः गणश इति गणाशः एव अस्मै सजातानिति सा जातान् अवेति रुन्धे अनूच्यमान इत्यनु उच्यमाने एति साधयति विषम् एव अस्मै अनुवर्त्मानमित्यनुवर्त्मानं करोति आदित्यं चरुं तिरिति वपेत् संग्राममिति संग्रामम् उपप्रयास्यन्नित्युपप्रयास्यन् इयं वै अदितिः अस्याम् एव पूर्वे प्रतीति तिष्ठन्ति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् आयतनमित्या आयतनं गत्वा संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सर इति संवत्सरः खलु वै देवानाम् आयतनमित्या आयतनम् एतस्मात् वै आयतनादित्या आयतनात् देवाः असुरान् अजयन् यत् वैश्वानरं द्वादशकपालमिति द्वादशकपालं निर्पपतीति निःपपति देवानाम् एव आयतन इत्या आयतने यतते जयति तं संग्राममिति संग्रामम् एतस्मिन् वै एतौ मृजाते इति यः विद्विषाणयोरिति विद्विषाणयोः अन्नम् अत्ति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् विद्विषाणयोरिति विद्विषाणयोः अन्नं जग्ध्वा संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितमिति संवत्सरस्वदितम् एव अत्तेन अस्मिन् मृजाते इति संवत्सरायेति संवत्सराय वै एतौ समिति अमाते इति यौ सममाते इति सम् अमाते एतयोः यः पूर्वः अभिदृश्यतीत्यभिदृश्यति तं वरुणः गृह्णाति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् सममानयोरिति सम् अमानयोः पूर्वः अभिदृश्येत्यभिदृश्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरमिति संवत्सरम् एव आप्त्वा निर्वरुणमिति निः वरुणम् परस्तात् अभीति दृश्यति न एनं वरुणः गृह्णाति आव्यं वै एषः प्रतीति गृह्णाति यः अविं प्रतिगृह्णातीति प्रतिगृह्णाति वैश्वानरम् द्वादशकपालमिति द्वादशकपालं निरिति वपेत् अविं प्रतिगृह्येति प्रतिगृह्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितामिति संवत्सरस्वदिताम् एव प्रतीति गृह्णाति न आव्यं प्रतीति गृह्णाति
आत्मनः वै एषः मात्राम् आप्नोति यः उभयादत् प्रतिगृह्णातीति प्रतिगृह्णाति अश्वं वा पुरुषं वा वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् उभयादत् प्रतिगृह्येति प्रतिगृह्य संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः संवत्सरस्वदितमिति संवत्सरस्वदितम् एव प्रतीति गृह्णाति न आत्मनः मात्राम् आप्नोति वैश्वानरं द्वादशकपालमिति द्वादशकपालं निरिति वपेत् सनिम् एष्यन् संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः यदा खलु वै संवत्सरमिति संवत्सरं जनतायां चरति अथ सः धनार्घ इति धनार्घः भवति यत् वैश्वानरं द्वादशकपालमिति द्वादशकपालं निर्वपतीति निवपति संवत्सरसातामिति संवत्सरसाताम् एव सनिम् अभिप्रेति च्यवते दानकामा इति दानकामाः अस्मै प्रजा इति प्राजाः भवन्ति यः वै संवत्सरमिति संवत्सरं प्रयुज्य न विमुञ्चतीति विमुञ्चति अप्रतिष्ठान इत्यप्रतिष्ठानः वै सः भवति एतम् एव वैश्वानरं पुनः आगत्य निरिति वपेत् यम् एव प्रयुङ्क्त इति प्रायुङ्क्ते तं भागधेयेनेति भागधेयेन वीति मुञ्चति प्रतिष्ठित्य इति प्रतिष्ठित्यै यया रज्ज्वा उत्तमामित्युत्तमां गाम् आजेदित्या अजेत् तां भ्रातृव्याय प्रेतिहिणुयात् निरृतिमिति निहिरितिम् एव अस्मै प्रेतिहिणोति ऐन्द्रं चरुं निरिति वपेत् पशुकाम इति पशुकामः ऐन्द्राः वै पशवः इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै पशून् प्रेति यच्छति पशुमानिति पशुमान् एव भवति चरुः भवति स्वात् एव अस्मै योनेः पशून् प्रेति जनयति इन्द्राय इन्द्रियावत इति इन्द्रियावते पुरोडाशम् एकादशकपालमित्येकादशकपालं निरिति वपेत् पशुकाम इति पशुकामः इन्द्रियं वै पशवः इन्द्रम् एव इन्द्रियावन्तमिति इन्द्रियावन्तं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै इन्द्रियं पशून् प्रेति यच्छति पशुमानिति पशुमान् एव भवति इन्द्राय घर्मवत इति घर्मवते पुरोडाशम् एकादशकपालमित्येकादशकपालं निरिति वपेत् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै घर्मः इन्द्रम् एव घर्मवन्तमिति घर्मवन्तं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति इन्द्राय अर्कवत इत्यर्कवते पुरोडाशम् एकादशकपालमित्येकादशकपालं निरिति वपेत् अन्नकाम इत्यन्नकामः अर्कः वै देवानाम् अन्नम् इन्द्रम् एव अर्कवन्तमित्यर्कवन्तम् स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्नादः एव भवति इन्द्राय घर्मवत इति घर्मवते पुरोडाशम् एकादशकपालमित्येकादशकपालं निरिति वपेत् इन्द्राय इन्द्रियावत इति इन्द्रियावते इन्द्राय अर्कवत इत्यर्कवते भूतिकाम इति भूतिकामः यत् इन्द्राय घर्मवत इति घर्मवते निर्वपतीति निवपति
शिरः एव अस्यातेन करोति यत् इन्द्राय इन्द्रियावत इति इन्द्रियावत आत्मानम् एव अस्यातेन करोति यत् इन्द्राय अर्कवत इत्यर्कावत भूतः एव अन्नाद्य इत्यन्न अद्य प्रतीति तिष्ठति भवति एव इन्द्राय अगंहो मुच इत्यगंहः मुच पुरोडाशम् एकादशकपालमित्येकादश कपालम् निरिति वपेत् यः पाप्मना गृहीतः स्यात् पाप्मा वै अभिमातिरित्यभि पाप्मा वै अगंहः इन्द्रम् एव अगंहो मुचमित्यगंहः मुचम् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव एनम् पाप्मनः अगंहसः मुञ्चति इन्द्राय वैमृधाय पुरोडाशम् एकादशकपालमित्येकादश कपालम् निरिति वपेत् यम् महायज्ञ इति महायज्ञः न उपनमेदित्युपानमेत् एते इति वै महायज्ञस्येति महायज्ञस्य अन्त्ये इति तनु इति यत् अर्काश्वमेधावित्यर्क अश्वमेधौ इन्द्रम् एव अर्काश्वमेधवन्तमित्यर्काश्वमेधवन्तम् स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मै अन्ततः महायज्ञमिति महायज्ञम् च्यावयति उपेति एनम् महायज्ञ इति महायज्ञः नमति इन्द्राय अन्वृजव इत्यनुरुजवे पुरोडाशम् एकादशकपालमित्येकादश कपालम् निरिति वपेत् ग्रामकाम इति ग्रामकामः इन्द्रम् एव अन्वृजुमित्यनुरुजुम् स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सजातानिति सा जातान् अनुकानित्यनुकान् करोति ग्रामी एव भवति इन्द्राण्यै चरुम् निरिति वपेत् यस्यासेना असगंशितेत्यसंशिता इव स्यात् इन्द्राणी वै सेनायै देवता इन्द्राणीम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सा एव अस्य सेनां समितिष्यति बल्बजा
एकादश कपालम् निरति वपेत् यस्मै प्रत्तम् इव सत् न प्रदीयेतेति प्रदीयेत इन्द्रम् एव प्रदातारमिति प्रदातारम् स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै प्रेति धापयति इन्द्राय सूत्राम्न इति सूत्राम्ने पुरोडाशम् एकादशकपालमित्येकादशकपालम् निरति वपेत् अपरुद्ध इत्यपरुद्धः वा संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभन शोभमानः कल्याणः
अपरुध्यमान इत्यपरुध्यमानः वा इन्द्रम् एव सुत्रामानमिति सूत्रामाणं स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं त्रायते अनपरुध्य इत्यनपरुध्यः भवति इन्द्रः वै सदृङ् सदृङ् देवताभिः आसीत् सः न व्यावृतमिति वि आवृतम् अगच्छत् सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् तस्मै एतम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् निरिति अवपत् तेन एव अस्मिन् इन्द्रियम् अदधात् शक्वरी इति याज्यानुवाक्ये इति याज्या अनुवाक्ये अकरोत् वज्रः वै शक्वरी सः एनं वज्रः भूत्यै ऐन्धा सः अभवत् सः अबिभेत् भूतः प्रेति मा आधक्ष्यति इति सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् सः प्रजापतिमिति प्रजापतिं पुनः उपेति अधावत् सः प्रजापतिरिति प्रजापतिः शक्वर्याः अधीति रेवतीं निरिति अमिमीता शान्त्यै अप्रदाहायेत्यप्रदाहाय यः अलं श्रियै सन् सदृङ् सदृङ् समानैः स्यात् तस्मै एतम् ऐन्द्रम् एकादशकपालमित्येकादशकपालं निरिति वपेत् इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियं दधाति रेवती पुरोऽनुवाक्येति पुरः अनुवाक्या भवति शान्त्यै अप्रदाहाय त्यप्रदाहाय शक्वरी याज्या वज्रः वै शक्वरी सः एनं वज्रः भूत्यै इन्धे भवति एव आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निरिति वपेत् अभिचरन्नित्यभिचरन् सरस्वती आज्यभागेत्याज्य भागा स्यात् बार्हस्पत्यः चरुः यत् आज्ञा वैष्णव इत्याज्ञा वैष्णवः एकादशकपाल इत्येकादशकपालः भवति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा